इस मंत्र का जाप करने वाला एक निश्चिंत जीवन जी सकता है, क्योंकि वह जानता है कि भगवान राम जिंदगी के हर कदम पर उनके साथ खड़े हैं और जरूरत पड़ने पर सही राह दिखाएंगे। शक्तिशाली राम मंत्र का पालन करने से व्यक्ति के जीवन में स्थिरता आती है और इच्छा शक्ति दृढ़ होती है, जो व्यक्ति को अंदर से मजबूत बनाता है। ओम दशरथे विघ्ने सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। ओम दशरथ विघ्ने सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। ओम दशरथे विघ्ने सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। ओम दशरथे विघ्ने सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। ओम दशरथ विघ्ने सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। ओम दशरथे विघ्ने सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। ओम दशरथे विघ्ने सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। ओम दशरथ विघ्ने सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। ओम दशरथे विघ्ने सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। ओम दशरथे विघ्ने सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। ओम दशरथ विघ्ने सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। ओम दशरथे विघ्ने सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। ओम दशरथे विघ्ने सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। ओम दशरथ विघ्ने सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। ओम दशरथे विघ्ने सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। ओम दशरथे विघ्ने सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। ओम दशरथ विघ्ने सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। ओम दशरथे विघ्ने सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। ओम दशरथे विघ्ने सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। ओम दशरथ विघ्ने सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। ओम दशरथे विघ्ने सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। ओम दशरथे विघ्ने सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। ओम दशरथ विघ्ने सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। ओम दशरथे विघ्ने सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। ओम दशरथे विघ्ने सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। ओम दशरथ विघ्ने सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। ओम दशरथे विघ्ने सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। ओम दशरथे विघ्ने सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। ओम दशरथ विघ्ने सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। ओम दशरथे विघ्ने सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। ओम दशरथे विघ्ने सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। ओम दशरथ विघ्ने सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। ओम दशरथे विघ्ने सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। ओम दशरथे विघ्ने सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। ओम दशरथ विघ्ने सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। ओम दशरथे विघ्ने सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। ओम दशरथे विघ्ने सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। ओम दशरथ विघ्ने सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। ओम दशरथे विघ्ने सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्।
ॐ दशरथे विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथ विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथे विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथे विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथ विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथे विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथे विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथ विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथे विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथे विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथ विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथे विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथे विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथ विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथे विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथे विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथ विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथे विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथे विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथ विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथे विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथे विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथ विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथे विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथे विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथ विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथे विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथे विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथ विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथे विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथे विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथ विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथे विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथे विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथ विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथे विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथे विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथ विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथे विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथे विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथ विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथे विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्।
ॐ दशरथे विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथ विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथे विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथे विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथ विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथे विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथे विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथ विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथे विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथे विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथ विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथे विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथे विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथ विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथे विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथे विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथ विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथे विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथे विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथ विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथे विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथे विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथ विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथे विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथे विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथ विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथे विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथे विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथ विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथे विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथे विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथ विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथे विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथे विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथ विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथे विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथे विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथ विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथे विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथे विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथ विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथे विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्।
ॐ दशरथे विघ्नेः सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्।